ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अद सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगयुञ्जन्म मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु ज्ञानन्तेगं सविज्ञानं हृदौ वक्ष्याम्श्चेतसः यज्ञात्वा नेह भूयोऽन्यत् नात्य नात्य नात्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यदधिसिद्धये यदतामभिसिद्धानां कच्चिन्मा वेत्ति तत्त्वतः। भूमिरापो नलो वायुः गं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदन्धार्यते जगत् एतद् योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं श्रोत्रे मणिघना इव रसोऽहं कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणव सर्वेदेषु शब्दके पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिमतामस्मि तेजस्विनामहं फलं फलप्रदां चागं कामराग विवर्जितं धर्मावृद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावः राजसास्तामसाश्च ये मत्त एवेदि तान् विद्धि न त्वगन्तेषु देवमयि त्रिभिर्गुणमये भावैः एति सर्वमिदं जगत् मोहितं नाभिजानाति मामेव्यः परमव्ययं दैवी ह्येषा गुणमयी मम माया दुरत्यया। मायया प्रबुद्धज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां ज्ञानसुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं मम प्रियः उतारः सर्व एवैते ज्ञानित्वात्मैव मे मतम् आस्तितश्चगि युक्तात्मा मामेवानुत्तमां गतिं बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिदं स महात्मासु दुर्लभः कामैस्तैर्हृतज्ञानाः
प्रपद्यन्तेऽन्यदेवताः तन्नियममास्ताय प्रकृत्या नियताश्वया यो यो माय्मान् तनुं भक्तः श्रद्धया चिरुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विद्धाम्यहम् शतया श्रद्धया युक्तः तस्याराधनमीहति लभते शतधः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेतसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामभि अव्यक्तव्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः परं भावमजानन्तः मामव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समधीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि माधुवेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप येषां द्वन्द्वकदं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय माश्रित्य यदन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं शातिभूतातिदैवं मां साधीयज्ञञ्च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अद अष्टमोऽध्यायः अक्षरब्रह्म योगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र ते केऽस्मिन् मधुसूदन प्रयाणकाले च कथम् ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितम् अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञो हमेवात्र कृदावर अन्धकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावम् याति नास्त्यत्र संशयः ययैवापि स्मरन् भावम् यजत्यन्ति कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुत्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् मनोरणीयां समनुस्मरेत्यः सर्वस्य दातारमचिन्त्य रूपम्
आदित्यवर्णन् तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगफलेन चैव भ्रूर्मध्ये प्राणमावेक्ष्य सम्यक् सदं परं पुरुषमुपैति दिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यदयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं शङ्करेण प्रवीक्षये सर्वद्वारनि संयम्य मनोहृदि निरुद्य च मूर्ध्यात्मनः प्राणम् आस्तितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयादित्यजन्तेऽहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनाल् लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्यतु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यन्तम् हर्यत् ब्रह्मणो विदुः रात्रियुगसहस्रान्ताम् देहोरात्रविदो जनाः अव्यक्ताव्यक्तयः सर्वाः प्रभवन्त्यहारहमे रात्रियागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतक्रामस्य एवायं भूत्वा प्रलीयते रात्रियागमे वच पार्थ प्रभवत्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनिश्यति अव्यक्तोऽक्षरयुक्तः समाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्तस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले द्वनावृत्ति आवृत्तिं चैव योगिनः प्रयादायान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरशुक्लः मासा उत्तरायणं तत्र प्रयादा गच्छन्ति ब्रह्म विदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं योगी प्राप्य निवर्तते शुक्लकृष्णे घदीह्यते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति शाक्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्री परमात्मने नमः।
श्रीमद्भगवद्गीता अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवीक्ष्याम्यनसूयवे ज्ञानं विज्ञानशगिदं यज्ञात्वा मोक्षयसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षाक्षवहमन्धर्म्यम् शुशकौ वर्धकमव्ययम् अस्तरस्तदा न पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युं संसारवर्त्मनि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मदस्थानि सर्वभूतानि न चागन्तीष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरम् भूतपृन्न च भूतस्थः ममात्मा भूतभावनः यदाकाशात्सस्थितो नित्यं वायुः सर्वत्र को महान् तथा सर्वाणि भूतानि मत्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनं शक्तन्तो तेषु कर्मसु मया त्यशेन प्रकृतिः क्रियते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीतनुमाश्रितम् परं भावमजानन्तः मम भूतमगेश्वरम् मोकाशामोगकर्माणः मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यदन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते यज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन प्रकृत्वेन बहुधा विश्वतो मुखम् अहं क्रदुरहैज्ञः स्वदाहमहमौषधम् मन्त्रोऽहम् अहमेवाद्यम् अहमग्निरहं श्रुतम् पिताहमस्य जगतः माता पितामहः वेद्यं पवित्रमोङ्कारः वृक्षाम यजुरेव च कदिर्भर्ता प्रभुः निवासस्तरणं सुकृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययं तपां यगमहर्षं निकृंशां युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चागमर्जुन त्रैविद्या मां त्रैविद्या मां सोमपापूतपापाः यज्ञैरिष्ट्वा स्वर्गगतिं प्रार्थयन्ते ये पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा सर्वलोकौ विचालम् क्षीणे पुण्ये मध्ये लोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः कदा कदं कामकामा लभन्ते अनन्यया चिन्तयन्तो मां ये जानः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम्
येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानं भोक्ता सम्प्रभुरेव च न तु मामभिजानन्ति नादश्यवन्ति ते यान्ति देवव्रताः देवान् पितॄन् यान्ति पितृवृताः भूतानि यान्ति भूतेज्ययाः यान्ति मत्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या परच्यति तदहं हृदस् अश्नामि पर्यतात्मनः यत्करोषि यदज्ञासि यज्जुहोषि तदासि यत्त पश्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेव मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव च मन्तव्यः सम्यक् व्यवस्थितो शिशः क्षिप्रं भवति धर्मात्मा सत्त्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्रह्माणः पुण्याः भक्ता राजर्षयस्तथा अनन्त्यमशुकल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः विभूति योगः। श्री भगवान् उवाच भूय एव महाबाहो शृणु मे परमौ वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिज्ञानमसम्मोहः तमः सुखं दुःखं भवो भावग यञ्चापयमेव च अहिंसा समता दुष्टिः तपोदानैर्यचो यशः भवन्ति भावा भूतानां तयैव प्रदत्विताः महर्षयः सप्त पूर्वे तत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमा प्रजाः एता विभूतिं योगं च मम वेत्ति तत्त्वतः येषोऽभिगम्येन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां पावशमन्विताः मच्चित्ता मत्कदप्राणाः मोदयन्तः परस्परं कदयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च
तेषां सततयुक्तानां जतां प्रीतिपूर्वकं तथामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजन्तमः नाशयाम्यात्मभावस्तग ज्ञानदीपेन पार्श्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजौ विभुम् आहुस्त्वां ऋष्यः सर्वे देवर्षिर्नारदस्तथा अशितो देवलो व्यासः स्वयं चैव प्रविशिमे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न हि ते बहवन् व्यक्तिं विदुर्देवानतानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश वेदद्देव जगत्पते वक्तुमर्हस्य शेचेन दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् मां त्वं व्याप्य तिष्ठसि कदौ विद्यामहै योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं भूतिं च जनार्दन भूयः कथय तृप्तिः शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः पुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताश्रयस्थितः अगमादिश्च मत्यञ्च भूतानामन्त एव च आदित्यानामगौ विष्णुः ज्योतिषां रविरंशुमान् मरीषि मरुतामस्मि नक्षत्राणाम् अकं शशि महं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वाशवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्येषु अक्षररक्षसां वसूनां भावगश्चास्मि मेरुश्चिकरिणामकं रोदन् च मुख्यं मां विद्धि पात बृहस्पतिम् सेनानीनामहं स्कन्दः शरशामस्मि चाकरः साहरः महिषीणां भृहुरहं गिरामस्मयेकमक्षरं यज्ञाञ्जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः दानां कविलो मुनिः उच्चैस्रवशमत्स्वानां विद्धिमा अमृतोद्भवम् ऐरावदं गजेन्द्राणां नाराणां च नराधिपम् आयुधा नामहौ वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्दश्चास्मि नागानां वरुणो यादशामकं पितॄणामर्यमा चास्मि मयः संयमतामकं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगोन्द्रोहं नैव दैत्यश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृदामहम् जशानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी
Bhagini, you are on mute. You're chanting on mute. Can you unmute yourself? वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहव्यासः कवीनामुशना कविः दण्डोतमयतामस्मि दीधिरश्मिजिहीषताम् मौनं चैवास्मि कुज्ञानां ज्ञानवतामहं यच्चाभि सर्वभूतानां बीजं तदहमर्जुन न तस्सस्ति विना यस्मान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष दुःखेशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद् विभूतिमस्तत्त्वं श्रीमधुर्जितमेव तत्तदेवावकश्चत्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन ज्ञातेन दवार्जुन विष्टव्याहमिदौ कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः। विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां तौ विस्तरशो मया त्वन्तः कमलपत्राक्ष माहात्म्यमभिचाव्ययम् एवमेतद्यथातत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि तदशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्वान् वसून् रुद्रान् अश्विनौ मरुदस्तथा बहून्यदृष्टपूर्वाणि पश्याच्चर्याणि भारत इगैकस्तञ्च कृत्स्नस्थं पश्चाद्य सचराचरं मम देहे पुराकेश यच्छान्त्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव चक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुत दर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्य सायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाचर्यमयं देवम् अनन्दं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि पासस्तुतिषि स्यात् पासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनोकथा अपद्यते
देवदेवस्य शरीरे पाण्डवस्तथा ततस्विस्मयाविष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच अर्जुन उवाच तदा भूतविशेषसङ्गम् कमलासहस्रम् विभूय सर्वाणि सदां दिव्यानि अनेकदन्ति वक्त्रज नैत्रं पश्यामि त्वं सर्वदेवं नान्तन्न मत्यन्न पुनस्तवादि पश्यामि विश्वेश्वर विश्वरूप कृतीनं कदीनं चक्रीनं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमौ वेदितव्यं त्वस्मस्य विश्वस्य परन्निधानं त्वमस्य शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि विद्वान् दीप्तहुदाशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् यावा पृथिव्योरिदमन्तरं हि व्याप्तं द्वैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुक्रन् तवेदं लोकत्रयं प्रव्यदितं महात्मन् अमिहि त्वां सुरशङ्खा विशन्ति केचित्पीता प्रज्ञलयो कृणन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः त्वन्दित्वां सुधिभिः पुष्कलापिः रुद्रादित्या वसवो ये च सात्याः विश्वेश्विनौ मरुदशोमपाच्च गन्धर्व्य यक्षाक्षुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिता चैव सर्वे रूपं महते बहुवक्त्रनेत्रं बाहु बहुबाहुरूपातं बहुतरं बहुतं श्राकरालं स्वालोक प्रव्यदितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदितान्तरात्मा विन्दामि चमं च विष्णो दंष्ट्राकरालानि च देमुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जानेन लभे च शर्म सीतदेवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सगैवाव निपालसङ्गैः भीष्मो द्रोणश्रुतपुत्रस्तदाशौ सदास्मीदियैरभियोधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते शूलितैतृत्तमाङ्कैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुगात्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तदैव नाशाय विशन्ति लोकाः तवाभिवक्त्राणि समृद्धवेगाः लेलिष्यसे क्रसमान् समस्तात् लोकान् समक्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समक्रं पाशस्तवोक्राः प्रदपन्ति विष्णो आत्यागिमेको भवानुग्ररूपः नमोऽस्तु ते देव वरप्रसीद विज्ञातुमिच्छामि भवन्तमाप्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वान्न
भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्माद्त्वमुत्तिष्ठ यचोलभस्व जित्वा शत्रून् पुङ्गश्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सय्यसाक्षिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तदान्यानवियोधवीरान् मया हृदां त्वं जहिन्मा व्यदिष्टा युध्यस्व जेतासि रणेशभग्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं जगत्कदं भीतप्रणम्य अर्जुन उवाच ताने ऋषिकेश तव प्रकृत्या जगत्प्रगुष्यत्यनुरज्यते च रक्षास्मि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् करीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्त देवेश जगन्निवास त्वमक्षरं सदसत्तत्परयत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानम् वेतासि वेद्यं च परं च शकेदि मत्वा प्रसभै यदुक्तं हे कृष्ण हे यातव एषकेति अजानता महिमानन्तवेतं मया प्रमादात् प्रणयेन वापि यच्चावहाशार्थमसत्कृदोषि विहारशय्या सन्नभोजनेषु एकोदवाप्यच्युत तत्समक्षं तत्क्षामये द्वामहमप्रमेयम् गीतासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरु करीयान् न त्वत्समोऽस्त्यधिः कुतोऽन्यः लोकत्रयेऽप्य प्रतिमव्यप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीक्यम् देव पुत्रस्य सखेव सख्युः प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा पयेन च प्रव्यदितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास विदीनं कदीनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहु भव विश्वमूर्ते श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेतं रूपं परं शर्षितात्मयोगात् तेजोमयो विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेद यज्ञादस्य यनैर्न तानैः न च क्रियाभिर्न तपोभिर्नुक्रैः एवं रूपश्चक्य अहन्नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमित्रुं ममेतं यपेदपि
व्यवेदभिप्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच यर्जुनौ वासुदेवस्तदुक्त्वा सुगौरूपं दर्शयामास भूयः आश्वासयामास च भीदमीनं भूत्वा पुनः सौम्य बभूव महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं कतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नागन् वेदैर्न तपसा न दानेन न सेज्यया शक्य एव विदो द्रष्टुं दृष्टवानसि मायता भक्त्या त्वनन्यया शक्यः अगमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन द्रष्टुं च परन्तप मत्कर्म कृत् मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेदि पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ता ये भक्ता त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं येषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः एत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमनित्यं च कूटस्थमचलं ध्रुवं तन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ताशक्तचेतसाम् अव्यक्ता हि कदिर्दुःखं देहवत्प्रवाप्यते ये तु सर्वाणि कर्माणि सन्न्यस्य मत्पराः अनन्येनैव योगेन ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदस्त्व मयि बुद्धिं निवशिष्यसि मय्येव भूत्वन्न संशयः अध चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन तदग निच्चाप्तुं धनञ्जय अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव मदधर्मपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः शुगः क्षमी सन्तुष्टः सदकैर्योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोकः योगानोद्विजते च यः हर्षामक्षभयोद्वेगैः मुक्तयः स च मे प्रियः अनपेक्षुचिदक्षग उदासीनो कदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हिरुष्यति न द्वेष्टि न
न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं प्रोक्तं पर्युपासते श्रद्धाना मत्परमाः भक्ता तेऽतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। धन्यवादः।